मूकपञ्चशति मन्दस्मितशतकम्। यान्ति लोहितभावमभ्रतटिनी धातुच्चटाकर्दमैर्भान्ति बालगभस्तिमालिकिरणैर्मेघूवली शारदीः बिम्बोष्ठद्युतिपुञ्जचुम्बनकला शोणायमानेन ते कामाक्षि स्मितरोचिषा समदशाम् आरोढुमाकाङ्क्षते। श्रीकामाक्षी मुखेन्दुभूषणमिदं मन्दस्मितं तावकं नेत्रानन्दकरं तथा हिमकरो गच्छेद्यथा तिग्मताम्। शीतं देवि यथा तथा हिमजलं सन्तापमुद्रास्पदं श्वेतं किञ्च तथा यथा मलिनतां धत्ते च मुक्तामणिः। त्वन्मन्दस्मितमञ्जरीं प्रसृमरां कामाक्षि चन्द्रातपं सन्तः सन्ततमामनन्त्यमलता तल्लक्षणं लक्ष्यते। अस्माकन्न धुनोति तापमधिकं धूनोति नाभ्यन्तरं ध्वान्तं तत्खलु दुःखिनो वयमग्नि केनेति नो विद्महे। नम्रस्य प्रणयप्ररोहकलहच्छेदाय पादाब्जयोर्मन्दं चन्द्रकिशोरशेखरमणेः कामाक्षि रागेण ते। बन्धूकप्रसवश्रियं जितवतो बंहीयसीं तादृशीं बिम्बोष्ठस्य रुचिं निरस्य हसित ज्योत्स्नावयस्यायते। मुक्तानां परिमोचनं विदधतस्तत्प्रीतिनिष्पादिनी भूयो दूरत एव धूतमरुतस्तत्पालनं तन्वती। उद्भूतस्य जलान्तरादविरतं तद्दूरतां जग्मुषी कामाक्षि स्मितमञ्जरी तव कथं कम्बोस्तुलामश्नुते। श्रीकामाक्षि तव स्मितद्युतिझरी वैदग्ध्यलीलायितं पश्यन्तोऽपि निरन्तरं सुविमलं मन्याजगन्मण्डले। लोकं हासयितुं किमर्थमनिशं प्राकाश्यमातन्वते मन्दाक्षं विरहय्य वस्तु विभवं मन्दारचन्द्रादयः। क्षीराब्धिरपि शैलराजतनये त्वन्मन्दहासस्य च श्रीकामाक्षीवलक्षमोदयनिधेः किञ्चिद्भिदां ब्रूमहे। एकस्मै पुरुषाय देवि स ददौ लक्ष्मीं कदाचित् पुरा सर्वेभ्योऽपि ददात्यसौ तु सततं लक्ष्मीं च वागीश्वरीम्। श्रीकाञ्चीपुररत्नदीपकलिके तान्येव विश्वान्तरे चाकोराणि चराचरेश्वरि परं धन्यानि मन्यामहे। कम्पातीरकुटुम्बचङ्क्रमकला चञ्चूनि चञ्चूपुटैर्नित्यं यानि तव स्मितेन्दुमहसा मा स्वादमातन्वते। शैत्यप्रक्रममाश्रितोऽपि नमतां जाड्यप्रथां धूनया रागव्यञ्जनपेशलोऽपि गिरिशे वैमल्यमुल्लासयन्। लीलालापपुरःसरोऽपि सततं वाचं यमान् प्रीणया कामाक्षि स्मितरोचिषां तव समुल्लासः कथं वर्ण्यते। क्षोणीचञ्चलमेखलामुखरितं लीलागतं मन्थरं भ्रूवल्लीचलनं कटाक्षवलनं मन्दाक्षवीक्षाचणं यद्वैदग्ध्यमुखेन मन्मथरिपुं सम्मोहयत्यञ्जसा श्रीकामाक्षी तव स्मिताय सततं तस्मै नमस्कुर्महे। श्रीकामाक्षि मनोज्ञमन्दहसित ज्योतिष्प्ररोहे तव स्फीतश्वेतिमसार्वभौमसरणि प्रागल्भ्यमभ्येयुषी। चन्द्रोऽयं युवराजतां कलयते चेटीधुरं चन्द्रिका गङ्गा सा च सुधाझरी सहचरी साधर्म्यमालम्बते। ज्योत्स्ना किं तनुते फलं तनुमता मौष्ण्यप्रशान्तिं विना त्वन्मन्दस्मित रोचिषा तनुमतां कामाक्षि रोचिष्णुना। सन्तापोऽपि निवार्यते नववचः प्राचुर्यमङ्कूर्यते सौन्दर्यं परिपूर्यते जगति सा कीर्तिश्च सञ्चार्यते। वैमल्यं कुमुदश्रियां हिमरुचः कान्त्यैव सन्धुक्ष्यते ज्योत्स्नारोचरपि प्रदोषसमयं प्राप्यैव सम्पद्यते। स्वच्छत्वं नवमौक्तिकस्य परमं संस्कारतो दृश्यते कामाक्ष्म्यास्मितदीधितेर्विशदिमा नैसर्गिको भासते। प्राकाश्यं परमेश्वरप्रणयिनी त्वन्मन्दहासश्रिया श्रीकामाक्षी मम क्षिणोतु ममता वैचक्षणीमक्षयां। यद्भीत्येव निलीयते हिमकरो मेघोदरे शुक्तिका गर्भे मौक्तिकमण्डली च सरसी मध्ये मृणाली च सा। हेरम्बे च गुहे च हर्षभरितं वात्सल्यमङ्कूरयान् मारद्रोहिणि पूरुषे सह भुवं प्रेमाङ्कुरं व्यञ्जयत्। आनम्रेषु जनेषु पूर्णकरुणा वैदग्ध्यमुत्तालयन् कामाक्षि स्मित मञ्जरी तव कथङ्कारं मया कथ्यते। सङ्क्रुद्धद्विजराजकोऽप्यविरतं कुर्वन् विजयसङ्गमं वाणीपद्धतिदूरगोऽपि सततं तत्साहचर्यं वहन्। अश्रान्तं पशुदुर्लभोऽपि कलयन् पातौ पशूनां रतिं श्रीकामाक्षी तव स्मितामृतरस स्यन्दो मयि स्पन्दताम्। श्रीकामाक्षि महेश्वरे निरुपमा प्रेमाङ्कुरप्रक्रमं नित्यं यः प्रकटीकरोति सहजा मुन्निद्रयन्माधुरीं तत्तादृक्तव मन्दहाससुषुमा मातः कथं मानितां तन्मूर्ध्नासुरनिघ्नगां च कलिकां इन्दोश्च तां निन्दति। ये माधुर्यविहारमण्डपभुवो ये शैत्यमुद्राकरा ये वैशद्यदशाविशेषसुभगास्ते मन्दहासाङ्कुराः। कामाक्ष्या सहजं गुणत्रयमिदं पर्यायतः कुर्वतां वाणीगुम्भनडम्बरे च हृदये कीर्तिप्ररोहे च मे। कामाक्ष्या मृदुलस्मितांशुनिकरात् आक्षान्तके वीक्षणे मन्दाक्षग्रहिलाहिमद्युतिमयूखाक्षेपदीपाङ्कुराः। दाक्ष्यं प्रक्ष्मणयन्तु माक्षिकगुडा द्राक्षाभवं वाक्षु मे। सूक्ष्मं मोक्षपथं निरीक्षितुमपि प्रक्षालयेयुर्मनः। जात्या शीतलशीतलानि मधुराण्येतानि पूतानि ते गङ्गानीव पयांसि देवि पटलान् यल्पस्मितज्योतिषाम्। ये नः पङ्कपरम्परामलिनता मेकाम्रनाथप्रिये प्रज्ञान्यात्सुतरां मदीयधिषणां प्रक्षालयन्तु क्षणात्। हरे श्रीनिवास।